सुश्रुतसंहिता सूत्रस्थानं प्रथमोऽध्यायः अथातो वेदोत्पत्तिम् अध्यायं व्याख्यास्यामः। यथोवाच भगवान् धन्वन्तरिः अथ खलु भगवन्तम् अमरवरं ऋषिगणपरिवृतम् आश्रमस्थं काशीराजं दिवोदासं धन्वन्तरिम् औपधेनव वैतरण अवरभ्र पौष्कलावत करवीर्य गोपुररक्षित सुश्रुतप्रभृतयः ऊचु। भगवन् शारीरमानसागन्तुभिर्व्याधिभिर्विविधवेदनाभिघातोपद्रुतान् सनाथान् अपि अनाथवद्विचेष्टमानान् विक्रोशतश्च मानवान् अभिसमीक्ष्य मनसिनः पीडा भवति। तेषां सुखैषिणां रोगोपशमार्थम् आत्मनश्च प्राणयात्रार्थं प्रजाहितहेतोरायुर्वेदं श्रोतुम् इच्छाम इह उपदिश्यमानम्। अत्रायत्तम् ऐहिकम् आमुष्णिकं च श्रेयः तद्भगवन्तम् उपपन्नास्म शिष्यत्वेन इति। तान् उवाच भगवान् स्वागतं वः सर्व एव अमीमांस्या अध्याप्याश्च भवन्तो वत्साः। इह खलु आयुर्वेदं नाम उपाङ्गम् अथर्ववेदस्य अनुत्पाद्यैव प्रजाः श्लोकशतसहस्रम् अध्यायसहस्राञ्च कृतवान् स्वयंभुः। ततोऽल्पायुष्वम् अल्पमेधस्त्वञ्च आलोक्य नराणां भूयोष्टधा प्रणीतवान्। तद्यथा शल्यं शालाक्यं कायचिकित्सा भूतविद्या कौमारभृत्यम् अगदतन्त्रं रसायनतन्त्रं वाजीकरणतन्त्रम् इति। अथ अस्य प्रत्यङ्गलक्षणसमासः। तत्र शल्यं नाम विविध तृण काष्ठ पाषाण पाशु लोह लोष्ट अस्थि बाल नख पूयास्राव दुष्टव्रणान्तर्गर्भशल्योद्धरणार्थं यन्त्रशस्त्रक्षाराग्निप्रणिधान व्रणविनिश्चयार्थञ्च। शालाक्यं नाम ऊर्ध्वजतृगतानां श्रवण नयन वदन घ्राणादि संश्रितानां व्याधीनाम् उपशमनार्थम्। कायचिकित्सा नाम सर्वांग संश्रितानां व्याधीनां ज्वर रक्तपित्त शोषोन्मादापस्मार कुष्ठमेहातिसारादीनाम् उपशमनार्थम्। भूतविद्या नाम देवासुर गन्धर्व यक्ष रक्ष पिशाच नाग ग्रहाद्युपसृष्टचेतसां शान्तिकर्म बलिहरणादिग्रहोपशमनार्थम्। कौमारभृत्यं नाम कुमारभरणधातृक्षीरदोषसंशोधनार्थं दुष्टस्तन्यग्रहसमुत्थानाञ्च व्याधीनाम् उपशमनार्थम्। अगदतन्त्रं नाम सर्प कीट लूता मूषकादिदष्ट विषव्यञ्जनार्थं विविधविषसंयोगोपशमनार्थञ्च। रसायनतन्त्रं नाम वयस्थापनम् आयुर्मेधाबलकरं रोगापहरणसमर्थञ्च। वाजीकरणतन्त्रं नाम अल्प दुष्ट क्षीण विशुष्करेतसाम् आप्यायन प्रसादोपचय जनन निमित्तं प्रहर्षजननार्थञ्च। एवम् अयम् आयुर्वेदो अष्टांग उपदिश्यते। अत्र कस्मै किम् उच्यताम् इति। त ऊचुः अस्माकं सर्वेषाम् एव शल्यज्ञानं मूलं कृत्वा उपदिशतु भगवान्। स उवाच एवम् अस्तु इति। त ऊचुर्भूयोऽपि भगवन्तम् अस्माकम् एकमतीनां मतम् अभिसमीक्ष्य सुश्रुतो भगवन्तं प्रक्ष्यति। अस्मै चोपदिश्यमानं वयम् अपि उपधारयिष्यामः। स उवाच एवम् अस्तु इति। वत्स सुश्रुत इह खलु आयुर्वेदप्रयोजनं व्याधिपसृष्टानां व्याधिपरिमोक्षः स्वस्थस्य रक्षणञ्च। आयुरस्मिन् विद्यते अनेन वा आयुर्विन्दन्ति इति आयुर्वेदः। तस्य अंगवरम् आद्यं प्रत्यक्ष आगम अनुमान उपमानैः अविरुद्धम् उच्यमानम् उपधारय। एतद्धि अंगं प्रथमं प्राक् अभिघात व्रणसरोहात् यज्ञशिरस्सन्धानाच्च श्रूयते हि यथा रुद्रेण यज्ञस्य शिरश्छिन्नम् इति। ततो देवा अश्विनौ अभिगम्य ऊचुः भगवन्तौ नः श्रेष्ठतमो युवां भविष्यथः भवद्भ्यां यज्ञस्य शिरस्सन्धातव्यम् इति। तौ ऊचतुः एवम् अस्तु इति। अथ तयोरर्थे देवा इन्द्रं यज्ञभागेन प्रासादयन् ताभ्यां
यज्ञस्य शिरस्संहितम् इति। अष्टास्वपि च आयुर्वेदतन्त्रेषु एतद् एव अधिकम् अभिमतम्। आशुक्रियाकरणात् यन्त्रशस्त्रक्षाराग्निप्रणिधानात् सर्वतन्त्रसामान्याच्च तदिदं शाश्वतं पुण्यं स्वर्ग्यं यशस्यम् आयुष्यं वृत्तिकरञ्च इति। ब्रह्मा प्रोवाच ततः प्रजापतिरधिजगे तस्माद् अश्विनौ अश्विभ्याम् इन्द्रः इन्द्रादहं मया तु इह प्रदेयम् अर्थिभ्यः प्रजाहितहेतोः। भवति चात्र अहं हि धन्वन्तरिरादिदेवो जरारुजा मृत्युहरो मराणां शल्याङ्गमङ्गैरपरेरुपेतं प्राप्तोऽस्मि गां भूय इहोपदेष्टुम्। अस्मिन् पञ्चमहाभूतशरीरसमवायपुरुष इति उच्यते। तस्मिन् क्रिया सोऽधिष्ठानं कस्मात् लोकस्य वैविध्यात्। लोको हि द्विविधः स्थावरो जङ्गमश्च द्विविधात्मक एव आग्नेयः सौम्यश्च तद्भूयस्त्वात्। पञ्चात्मको वा तत्र चतुर्विधो भूतग्रामः संस्वेदज जरायुज अण्डज उद्भिज्ज संज्ञः। तत्र पुरुषप्रधानम् तस्योपकरणम् अन्यत् तस्मात् पुरुषोऽधिष्ठानम्। तद्दुःखसंयोगा व्याधय उच्यन्ते। ते चतुर्विधाः आगन्तवः शारीराः मानसाः स्वाभाविकाश्च इति। तेषाम् आगन्तवो अभिघातनिमित्ताः। शारीरास्तु अन्नपानमूला वातपित्तकफशोणितसन्निपातवैषम्यनिमित्ताः। मानसास्तु क्रोध शोक भय हर्ष विषाद ईर्षा अभ्यसूया दैन्य मात्सर्य काम लोभ प्रभृतयः इच्छाद्वेषभेदैर्भवन्ति। स्वाभाविकास्तु क्षुत् पिपासा जरा मृत्यु निद्रा प्रभृतयः। त एते मनश्शरीराधिष्ठानाः। तेषां संशोधन संशमन आहार आचाराः सम्यक् प्रयुक्ता निग्रहहेतवः। प्राणिनां पुनर्मूलम् आहारो बलवर्णो यथाञ्च स षट्सु रसेषु आयत्तः। रसाः पुनर्द्रव्याश्रयाः द्रव्याणि पुनरौषधयः। तास्तु द्विविधाः स्थावरा जङ्गमाश्च। तासां स्थावराश्चतुर्विधाः वनस्पतयो वृक्षा वीरुद् औषधय इति। तासु अपुष्पा फलवन्तो वनस्पतयः पुष्पफलवन्तो वृक्षाः प्रतानवत्यस्तम्भिन्यश्च वीरुधः फलपाकनिष्ठा औषधय इति। जङ्गमा खलु अपि चतुर्विधाः जरायुज अण्डज स्वेदज उद्भिज्जाः। तत्र पशुमनुष्यव्यालादयो जरायुजाः खग सर्प सरीसृप प्रभृतयो अण्डजाः कृमि कीट पिपीलिका प्रभृतय स्वेदजाः इन्द्रगोप मण्डूक प्रभृतय उद्भिज्जाः। तत्र स्थावरेभ्यस्त्वक्पत्र पुष्प फल मूल कंद निर्यास स्वरसादय प्रयोजनवन्तः। जङ्गमेभ्यश्चर्म नख रोम रुधिरादयः। पार्थिवाः सुवर्ण रजत मणि मुक्ता मनःशिला मृत्कपालादयः। कालकृता प्रवात निवात आतप छाया ज्योत्स्ना तमशीत उष्ण वर्षा अहोरात्र पक्ष मास ऋतु अयनादय संवत्सर विशेषाः। त एते स्वभावत एव दोषाणां साञ्चय प्रकोप प्रशम प्रतीकार हेतव प्रयोजनवन्तश्च। भवन्ति चात्र श्लोकाः। शारीराणां विकाराणाम् एष वर्गश्चतुर्विधः प्रकोपे प्रशमे चैव हेतुरुक्तश्चिकित्सकैः। आगन्तवस्तु ये रोगास्ते द्विधा निपतन्ति। मनस्यन्ये शरीरेऽन्ये तेषां तु द्विविधा क्रिया। शरीरपतितानां तु शारीरवदुपक्रमः मानसानां तु शब्दादिरिष्टो वर्गः सुखावहः। एवम् एतत् पुरुषो व्याधिरौषधं क्रियाकाल इति चतुष्टयं समासेन व्याख्यातम्। तत्र पुरुषग्रहणात् तत्सम्भवद्रव्यसमूहो भूतादिरुक्तस्तदङ्गप्रत्यङ्गविकल्पाश्च त्वङ्मांसास्थिशिरास्नायुप्रभृतयः। व्याधिग्रहणात् वातपित्तकफशोणितसन्निपातवैषम्यनिमित्ताः सर्व एव व्याधयो व्याख्याताः। औषधग्रहणात्
द्रव्य रसगुण वीर्य विपाकानाम् आदेशः। क्रियाग्रहणात् स्नेहादीनि छेद्यादीनि च कर्माणि व्याख्यातानि। कालग्रहणात् सर्वक्रियाकालानाम् आदेशः। भवति चात्र बीजं चिकित्सितस्यैतत् समासेन प्रकीर्तितं सविंशमध्यायशतम् अस्य व्याख्या भविष्यति। तच्च सविंशम् अध्यायशतं पैङ्क्यषु स्थानेषु तत्र सूत्र निदान शारीर चिकित्सित कल्पेषु अर्थवशात् संविभज्य उत्तरे तन्त्रे शेषान् अर्थान् वक्ष्यामः। भवति चात्र स्वयंभुवा प्रोक्तमिदं सनातनं पठेदि यः काशीपतिप्रकाशितं स पुण्यकर्मा भुवि पूजितो नृपैरसुक्षये शक्रसलोकतां व्रजेत इति श्रीसुश्रुतसंहितायां सूत्रस्थाने वेदोत्पत्तिर्नाम प्रथमोऽध्यायः।